जय श्री गणेश भक्तों, माना जाता है शिव पुत्र गणेश की कृपा जिन पर बनी रहती है उनके वहाँ कभी किसी चीज की कमी नहीं होती। आप लोगों के यदि जीवन में घर गृहस्थी में कोई बाधा है तथा धन इत्यादि में कोई कमी है तो आप लोग बिल्कुल भी निराश ना हो। आज हम आप लोगों को गणेश जी का एक ऐसा मंत्र बताने वाले हैं जिसके श्रवण मात्र से ही आपके घर में खुशियां खुशियां होगी तथा पैसों का भंडार भर जाएगा। और हाँ, आप लोग इस मंत्र का श्रवण अवश्य करें जिससे काफी पुण्य प्राप्त होता है। यदि आपको इस मंत्र का लाभ तुरंत ना दिखे तो नाराज मत होना, क्योंकि ईश्वर परीक्षा भी बहुत लेते हैं, वह आपको फल जरूर देंगे। यदि मित्रों आपकी पूरी श्रद्धा होगी तभी इसका लाभ आपको मिलेगा। मित्रों, आपको तो पता ही होगा, गणेश जी महाराज कहते हैं कि मनुष्य एकत्रित करता रह जाता है परंतु न तो उनके मन की भूख मिटती है और न ही शरीर की। इसलिए हमेशा अच्छे कर्मों को एकत्रित करना चाहिए, नहीं तो इस संसार से भूखे ही जाना पड़ेगा। मित्रों, आज जो हम मंत्र आपको बताने जा रहे हैं उन मंत्रों को 108 बार जाप या श्रवण अवश्य करें। ऐसा करने से गणेश जी की असीम कृपा आप पर हमेशा बनी रहेगी तथा आपको धन प्राप्ति से कोई नहीं रोक सकता। तो मित्रों, चलिए मंत्र को सुन लेते हैं, लेकिन उससे पहले जो आपको हमारा ये वीडियो पसंद आया हो तो वीडियो को दिल से एक लाइक अवश्य करिएगा और चैनल को सब्सक्राइब भी जरूर करना। और मित्रों, कमेंट में जय गणेश जी महाराज लिखकर अपनी उपस्थिति जरूर दिखाइएगा। प्रिय मित्रों, गणेश जी महाराज का मंत्र इस प्रकार है। हे गजानन शिव पुत्र पार्वती पुत्र श्री गणेश पालनम करोति वै भवतः आश्रय आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वै भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वती पुत्र श्री गणेशः पालनं करोति वयं भवतः
आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः
पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः।
हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु
कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः माधनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः
आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मादनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः
पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वै भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपां कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः। हे गजानन शिवपुत्र पार्वतीपुत्र श्रीगणेशः पालनं करोति वयं भवतः आश्रये आगच्छामः मा धनिकं समृद्धं च कुरु कृपा कुरु सर्वक्लेशान् दूरीकर्तुं जय श्री गणेशाय नमः।